कयामः त्रिज्यान्तरवर्ती साक्षात्काराङ्कनम् एतत् क्रमिकम्। प्रिय दर्शकाः नमस्कारः। अद्य दृष्ट्या अस्मत्समक्षं राजते कोल इंडिया लिमिटेड इत्यस्य समवायस्य IICM इत्यस्मिन् विभागे अभियन्त्रीरूपेण कार्यरतः दिव्यसानु पाण्डेयवर्यः। दिव्यसानुवर्य, वार्तावल्यां भवतः स्वागतमस्तु। धन्यवादः। वस्तुतः अभियन्त्रीरूपेण कश्चन जनः नाम संस्कृतं न अधीतवान् यः पूर्वं, सः कथमिव संस्कृतक्षेत्रे नाम संस्कृतज्ञाने स्निग्धमनः जातः? यतोहि शैशव एव मम माता मां संस्कृतं पाठितवती। माहेश्वरसूत्राणि, पाणिनिसूत्राणि, शब्दरूपाणि, धातुरूपाणि, वाक्यानाम् अभ्यासः। तदनन्तरं गणितेन विज्ञानेन साकमेव विद्यालये अपि 12शी कक्षापर्यन्तम् अहं संस्कृतम् अध्यगीषि। तदनन्तरं मम अभियान्त्रिकी अध्ययनकाले समयं प्राप्य अध्ययनात् परं संस्कृतनाटकानां, काव्यानां च अध्ययनं मया कृतं। यतोहि मम शिक्षाक्षयं न यायात् इति विचिन्त्य मया एवं तथा कृतं। तस्मात् संस्कृते काचित् गतिः वर्तते। नाम एतदर्थं कश्चन गुरुः अपि भवता लब्धः? मम माता एव मम आद्य गुरुः वर्तते। तदनन्तरं विद्यालये जनैः पाठितं। पुनः तत्र शास्त्रेषु अपि तत्र गुरवः सन्ति ये मां पाठितवन्तः। विशेषतः शुक्लयजुर्वेदे तत्र नाम एतदर्थं विशिष्टः समयः निष्कासितः? अध्ययनात् परम्। अस्तु, अध्ययनात् परं। नाम पारम्परिकं संस्कृतम् अध्ययनमपि? न, पारम्परिकं तु न जातं वर्तते। अस्तु, इदानीं संस्कृतमपि तत्र विश्वविद्यालये पठति? तत्र कार्येण साकमेव मया संस्कृते परास्नातकं कृतमस्ति। तदनन्तरम् इदानीं शोधकार्येपि प्रवृत्तः संस्कृतेनैव। तस्मिन् विशेषे समये, विशिष्टे समये सरलं संस्कृतं, कठिनं संस्कृतम् एवं विधः संवादः भवति। कदाचित् विवादः अपि जायते तत्सम्बद्धः, एतत्सम्बद्धः। तर्हि अहं ज्ञातुकामः यत् कश्चन अभियन्त्रिविशेषः संस्कृतं यदा नाम पठति, अधीतपूर्वः यदा जायते, तर्हि तस्य मनसि ईदृशान् विचारान् श्रुत्वा नाम कः विचारः उत्पन्नः भवति? सरलं संस्कृतं वा कठिनं वा एतत् विचारमेव वस्तुनिष्ठं नास्ति। यतोहि यत् किञ्चित् न ज्ञातमस्ति तत् सरलतरमपि काठिन्यं भजते। यत् किञ्चित् ज्ञातं वर्तते तत् कठिनतरमपि सरलताम् आप्नोति। तस्मात् उक्तं हि किम् अभ्यासस्य दुष्करं। तस्मात् शास्त्रस्य, व्याकरणस्य च कस्याश्चित् अपि भाषायाः यदि तत्र गतिः भवेत् तर्हि तत्र तस्याः भाषायाः व्याकरणस्य, तस्याः भाषायाः शास्त्राणाम् अभ्यासः तु करणीय एव। तस्मात् सारल्यस्य नाम्नि तत्र विवादः न स्यात्। आदौ तु सरलाभ्यासेन चलति, परन्तु तदनन्तरं व्याकरणाभ्यासः करणीय एव। तस्मात् वयं पश्यामः यत् विद्यालयेषु षष्ठीकक्षायामपि तत्र पदानि चित्वा मञ्जूषातः रिक्तस्थानपूर्तिः पृच्छ्यते। पुनः 12शी कक्षायामपि तथैव पृच्छ्यते, सैव क्रमः वर्तते। पुनः तत्र भौतिकशास्त्रं, गणितशास्त्रं 12शी कक्षापर्यन्तम् अधीत्य छात्रेषु तेषु विषयेषु यादृशी गतिः भवति तादृशी गतिः 12शी कक्षापर्यन्तं तथा संस्कृतम् अधीत्य प्रायः न भवति। किम् एतत् सरलसंस्कृतस्यैव तत्र फलमस्ति, न परिणामः वर्तते न वा इति तु निश्चयेन न कथितुं पारयामः। परन्तु तत्र स्तरीयं ज्ञानं भवेत्। तत्र पाठ्यक्रमः स्तरीयः स्यात् येन 12शी कक्षापर्यन्तम् अपि संस्कृतम् अधीत्य तत्र बोधः स्तरीयः स्यात्। संस्कृतम् अधीतुं, संस्कृतेन व्याहर्तुं तत्र महाकवीनां तत्र अध्ययने जनाः रताः भवेयुः, तावत् आवश्यकं वर्तते। तस्मात् सरलं नाम कठिनं नाम इति तु अभ्यासस्य विषयः। अभ्यासेन कठिनतरमपि तत् मूल्यं सरलताम् आप्नोति। वस्तुतः भवान् तु सुष्ठु संस्कृतं भाषते। अथ मया ज्ञातं, वस्तुतः मया अनुभूतं, दृष्टमपि, श्रुतमपि यत् भवान् तु संस्कृते नाम काव्ये अपि तथैव प्रीतिमान् अस्ति। स्वयमपि कविः अस्ति, काव्यं करोति, पद्यं निर्माति इति रचयति। तर्हि अहं तथाविधं नाम विषयमेव अत्र प्रश्नरूपेण उपस्थापयामि यत् छन्दो विषये नाम का तत्र मतिः भवति या?
संस्कृते तु कथितमेव तद्दोषौ शब्दार्थौ सगुणौ अनलङ्कृति पुनः क्वापि, तस्मात् तत्र छन्दसि अपि भूयात् वृत्तेपि भूयात्, तत्र गद्यमपि काव्यत्वं भजते संस्कृते, पुनः तत्र छन्दसा युक्तं काव्यं तु बहु मनोहरं भवति। तस्मात् तु वृत्तयुक्तं काव्यं मह्यम् अतीव रोचते। तर्हि नाम किञ्चन छन्दः अथवा नाम किञ्चन वृत्तम् आश्रित्य भवान् तत्र पद्यं श्रावयितुम् अर्हति संस्कृतेन? एतानि बहूनि सन्ति, परन्तु कुत्रचित् तत्र रेलस्थानके भारवाहकभ्रातुः कृते मया लिखितमासीत्। अहो परेषाम् अतिभारमेष वहन् श्रमस्वेद जलेन चार्द्रः विभाति धर्माचरणे व्रतीव परोपकाराय तपस्तपन्यः। एवं तत्र मम मनसि एव तत्र समागतः आसीत् तत्र तं भारवाहकं दृष्ट्वा। कः भावः विशेषः नाम सरलसंस्कृतेन भवान् अत्र विशदयतु। परेषामपि अतिभारं वहन् एषः भारवाहकः, स व्रती इव ऋषिः इव भाति। अन्येषां परोपकाराय, तथा मम मनसि विचारः समागतः आसीत्। संस्कृतम् अथ प्राकृतं नाम द्वयोः भाषयोः कतरत् नाम प्राचीनतरं, कतरत् प्राचीनं वा, एतस्मिन् विषये नाम जनाः तत्र विवदमानाः भवन्ति। तर्हि यतोहि भवान् स्वयमेव संस्कृतं नाम इदानीं तु अधीतवान्, तर्हि काव्यमपि लिखति, तर्हि संस्कृतप्राकृतभाषयोः नाम वैषम्यं यद्भवति अथवा अधिकं साम्यं यद्भवति तदाश्रित्य भवान् किं निरूपयितुम् अर्हति यत् संस्कृतप्राकृतयोः मध्ये कः सम्बन्धः? संस्कृतप्राकृतयोः मध्ये तु सनातनसम्बन्धः वर्तते, तत्र बाधः न वर्तते। पश्यतु, तत्र सर्वेषामपि प्रायः महाकवीनां कार्येषु नाटकेषु संस्कृतेन साकं तत्र प्राकृतमपि लसति। एकतः शकुन्तला प्राकृतेन गिरा व्याहरति, ततः दुष्यन्तः संस्कृतेन उत्तरति, तयोश्च अनुरागः जायते। एषा अस्ति संस्कृतप्राकृतयोः परम्परा, तत्र सनातनत्वं वर्तते। पुनः प्राकृतव्याकरणं यदि वयं पश्यामः हेमचन्द्रस्य, तत्र हेमचन्द्रस्य प्राकृतव्याकरणे तत्र लिखितम् अस्ति शेषं संस्कृतवत् सिद्धम्। ततः एव प्राप्यते यत् प्राकृतभाषायाः व्याकरणे यानि पदानि तत्र अवशिष्टानि सन्ति, तानि शेषभूतानि पदानि संस्कृतवत् सन्ति, संस्कृतवत् सन्ति। तस्मात् संस्कृतप्राकृतयोः तत्र कोऽपि विवादः न स्यात्, तत्र बाधः एव न वर्तते। ऊर्जाक्षेत्रे भवान् कार्यं करोति, तर्हि तत् सम्बद्धम् अनुभवम् अहं ज्ञातुकामः यत् संस्कृतेन भवान् योजयति यदि ऊर्जाक्षेत्रं तर्हि अथवा विज्ञानक्षेत्रं वा, तर्हि किमपि विशिष्टम् अनुभवं भवान् अर्जितवान् संस्कृतज्ञानात् परं? तत्र ऊर्जाक्षेत्रे वयं पश्यामः यत् शुक्लयजुर्वेदे एव तत्र ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः, तत्र त्यागपूर्वकं तत्र सस्टेनेबल् डेवलप्मेण्ट् यत्किञ्चित् कथ्यते, तस्य मूल्यानि सर्वाणि तत्र अस्माकं संस्कृतस्य साहित्ये वर्तते। तस्मात् तत्र विज्ञानं तु संस्कृते सर्वत्र लसति, एवं मया दृश्यते। आधुनिकः भवान् अथ संस्कृतज्ञः अपि, तर्हि अहं ज्ञातुकामः यत् संस्कृतम् इतोपि नाम अग्रे कथमिव प्रवर्धनीयम् इत्यस्मिन् विषये भवत्कः विचारः कः? आदौ श्रद्धा भवेत्, तदनन्तरं संस्कृतस्य अभ्यासः आवश्यकः, व्याकरणस्य अभ्यासः आवश्यकः, शास्त्राणाम् अभ्यासः आवश्यकः। तेन साकं तु संस्कृतेन जनाः व्याहरेयुः। संस्कृतव्यवहारेण संस्कृतस्य इतोपि संवर्धनं भविष्यति। श्रद्धा आवश्यकी वर्तते, अलं श्रद्धया तथा न भविष्यति। सत्यम्। अत्र भवता विशिष्टः समयः अस्मदर्थं निष्कासितः महोदय। वस्तुतः अहं दर्शकपक्षतः अथ स्वदलपक्षतः भवते धन्यवादान् समर्पयामि। नमो नमः। धन्योऽस्मि।